श्रीगणेशस्तोत्रं प्रह्लादकृतं। श्रीगणेशाय नमः। अधुना शृणु देवस्य साधनं योगदं परं। साधयित्वा स्वयं योगी भविष्यसि न संशयः। स्वानन्दः स्वविहारेण संयुक्तश्च विशेषतः। सर्वसंयोगकारित्वात् गणेशो माययायुतः। विहारेण विहीनश्च योगो निर्मायिकः स्मृतः। संयोगाभेदहीनत्वाद् भवः गणनायकः। संयोगायोगयोर्योगः पूर्णयोगसत्त्वयोगिनः। प्रह्लादगणनाथस्तु पूर्णो ब्रह्ममयः परः। योगिनं तं गणाधीशं प्राप्नुवन्तश्च दैत्यप। बुद्धिः सा पञ्चधा जाता चित्तरूपा स्वभावतः। तस्य माया द्विधा प्रोक्ता प्राप्नुवन्तीह योगिनः। तं विद्धिं पूर्णभावेन संयोगायोगवर्जितः। क्षिप्तं मूढं च विक्षिप्तमेकाग्रं च निरोधकं। पञ्चधा चित्तवृत्तिश्च सा माया गणपस्य वै। क्षिप्तं मूढं च चित्तं च यत्कर्मणि च विकर्मणि संस्थितं तेन विश्वं वै चलति स्वस्वभावतः। अकर्मणि च विक्षिप्तं चित्तं जानीहि मानद। तेन मोक्षमवाप्नोति शुक्लगत्या न संशयः। एकाग्रमष्टधा चित्तं तदैवैकात्मधारकं। सम्प्रज्ञातसमाधिस्थं जानीहि साधु सत्तमा। निरोधसंगितं चित्तं निर्वृत्तिरूपधारकम्। असम्प्रज्ञातयोगस्थं जानीहि योगसेवया। सिद्धिनानाविद्या प्रोक्ता भ्रान्तिदा तत्र सम्मता। माया सा गणनाथस्य त्यक्तव्या योगसेवया। पञ्चधा चित्तवृत्तिश्च बुद्धिरूपा प्रकीर्तिता। सिद्ध्यर्थं सर्वलोकाश्च भ्रमयुक्ता भवन्त्यतः। धर्मार्थकाममोक्षाणां सिद्धिभिन्ना प्रकीर्तिता। ब्रह्मभूतकरी सिद्धि सत्यक्तव्या पञ्चधा सदा। मोहदा सिद्धिरत्यन्त मोहधारकतां गता। बुद्धिः स चैव स सर्वत्र ताभ्यां खेलति विघ्नपः। बुद्ध्या यद्बुध्यते तत्र पश्चान्मोहः प्रवर्तते। अतो गणेशभक्त्या स मायया वर्जितो भवेत्। पञ्चधा चित्तवृत्तिश्च पञ्चधा सिद्धिमादरात्। त्वक्त्वा गणेशयोगेन गणेशं भज भावतः। ततः स गणराजस्य मन्त्रं तस्मै ददौ स्वयं। गणानां त्वेति वेदोक्तं स विधिं मुनिसत्तमा। तेन सम्पूजितो योगी प्रह्लादेन महात्मना। ययोग्रीसमदो दक्षः स्वर्गलोकं विहाय सा। प्रह्लादश्च तथा साधुः साधयित्वा विशेषतः। युगं योगीन्द्रमुखं स शान्तिशद्धरकोऽभवत्। विरोचनाय राज्यं स ददौ पुत्राय दैत्यपः। गणेशभजने योगी सशक्तः सर्वदा भवत्। सगुणं विष्णुरूपं च निर्गुणं ब्रह्मवाचकं। गणेशेन धृतं सर्वं कलांसेन न संशयः। एवं ज्ञात्वा महायोगी प्रह्लादो भेदमाश्रितः। हृदि चिन्तामणिं ज्ञात्वा भजदनन्यभावनः। स्वल्पकालेन दैत्येन्द्रः
शान्तियोगपरायणः शान्तिं प्राप्तो गणेशैनैक भावो भवत्तत्परः शापश्चैव गणेशेन प्रह्लादस्य निराकृतः न पूर्णदुष्टसङ्गेन भ्रान्तो भून्मयि मानद एवं मदं परित्यज हैकदन्तसमाश्रयात् असुरोऽपि महायोगी प्रह्लादः स बभूवः एतत् प्रह्लादमाहात्म्यं यः शृणोति नरोत्तमः पठेद्वा तस्य सततं भवेदोप्सितदायकम्। श्रीगणेशाय नमः। अधुना शृणु देवस्य साधनं योगदं परं साधयित्वा स्वयं योगी भविष्यसि न संशयः स्वानन्दः स्वविहारेण संयुक्तश्च विशेषतः सर्वसंयोगकारित्वात् गणेशो माययायुतः विहारेण विहीनश्च योगो निर्मायिकः स्मृतः संयोगाभेदहीनत्वाद् भवः गणनायकः संयोगायोगयोर्योगः पूर्णयोगसत्त्वयोगिनः प्रह्लादगणनाथस्तु पूर्णो ब्रह्ममयः परः योगिनं तं गणाधीशं प्राप्नुवन्तश्च दैत्यप बुद्धिः सा पञ्चधा जाता चित्तरूपा स्वभावतः तस्य माया द्विधा प्रोक्ता प्राप्नुवन्ति ह योगिनः तं विद्धिं पूर्णभावेन संयोगायोगवर्जितः क्षिप्तं मूढं च विक्षिप्तमेकाग्रं च निरोधकं पञ्चधा चित्तवृत्तिश्च सा माया गणपस्य वै क्षिप्तं मूढं च चित्तं च यत्कर्मणि च विकर्मणि संस्थितं तेन विश्वं वै चलति स्वस्वभावतः अकर्मणि च विक्षिप्तं चित्तं जानीहि मानद तेन मोक्षमवाप्नोति शुक्लगत्या न संशयः एकाग्रमष्टधा चित्तं तदैवैकात्मधारकं सम्प्रज्ञातसमाधिस्थं जानीहि साधु सत्तमा निरोधसङ्गितं चित्तं निर्वृत्तिरूपधारकम् असम्प्रज्ञातयोगस्थं जानीहि योगसेवया सिद्धिनानाविद्या प्रोक्ता भ्रान्तिदा तत्र सम्मता माया सा गणनाथस्य त्यक्तव्या योगसेवया पञ्चधा चित्तवृत्तिश्च बुद्धिरूपा प्रकीर्तिता सिद्ध्यर्थं सर्वलोकाश्च भ्रमयुक्ता भवन्त्यतः धर्मार्थकाममोक्षाणां सिद्धिभिन्ना प्रकीर्तिता ब्रह्मभूतकरी सिद्धि सत्यक्तव्या पञ्चधा सदा मोहदा सिद्धिरत्यन्त मोहधारकतां गता बुद्धि स चैव स सर्वत्र ताभ्यां खेलति विघ्नपः बुद्ध्या यद्बुध्यते तत्र पश्चान्मोहः प्रवर्तते अतो गणेशभक्त्या स मायया वर्जितो भवेत् पञ्चधा चित्तवृत्तिश्च पञ्चधा सिद्धिमादरात् त्वक्वा गणेशयोगेन गणेशं भज भावतः ततः स गणराजस्य मन्त्रं तस्मै ददौ स्वयं गणानां त्वेति वेदोक्तं स विधिं मुनिसत्तमा तेन सम्पूजितो योगी प्रह्लादेन महात्मना ययोग्रीसमदो दक्षः स्वर्गलोकं विहाय सा प्रह्लादश्च तथा साधुः साधयित्वा विशेषतः
योगं योगेन्द्रमुखं स शान्तिशद्धरको भवत् विरोचनाय राज्यं स ददौ पुत्राय दैत्यपः गणेशभजने योगी सशक्तः सर्वदा भवत् सगुणं विष्णुरूपं च निर्गुणं ब्रह्मवाचकं गणेशेन धृतं सर्वं कलांशेन न संशयः एवं ज्ञात्वा महायोगी प्रह्लादो भेदमाश्रितः हृदि चिन्तामणिं ज्ञात्वा भजदनन्यभावनः स्वल्पकालेन दैत्येन्द्रः शान्तियोगपरायणः शान्तिं प्राप्तो गणेशैनैकभावो भवत्तत्परः शापश्चैव गणेशेन प्रह्लादस्य निराकृतः न पूर्णदुष्टसङ्गेन भ्रान्तो भून्मयि मानद एवं मदं परित्यज हैकदन्तसमाश्रयात् असुरोऽपि महायोगी प्रह्लादः स बभूवः एतत् प्रह्लादमाहात्म्यं यः शृणोति नरोत्तमः पठेद्वा तस्य सततं भवेदोप्सितदायकम् श्रीगणेशाय नमः। अधुना शृणु देवस्य साधनं योगदं परं साधयित्वा स्वयं योगी भविष्यसि न संशयः स्वानन्दः स्वविहारेण संयुक्तश्च विशेषतः सर्वसंयोगकारित्वात् गणेशो माययायुतः विहारेण विहीनश्च योगो निर्मायिकः स्मृतः संयोगाभेदहीनत्वाद् भवः गणनायकः संयोगायोगयोर्योगः पूर्णयोगसत्त्वयोगिनः प्रह्लादगणनाथस्तु पूर्णो ब्रह्ममयः परः योगिनं तं गणाधीशं प्राप्नुवन्तश्च दैत्यप बुद्धिः सा पञ्चधा जाता चित्तरूपा स्वभावतः तस्य माया द्विधा प्रोक्ता प्राप्नुवन्तीह योगिनः तं विधिं पूर्णभावेन संयोगायोगवर्जितः क्षिप्तं मूढं च विक्षिप्तमेकाग्रं च निरोधकं पञ्चधा चित्तवृत्तिश्च सा माया गणपस्य वै क्षिप्तं मूढं च चित्तं च यत्कर्मणि च विकर्मणि संस्थितं तेन विश्वं वै चलति स्वस्वभावतः अकर्मणि च विक्षिप्तं चित्तं जानीहि मानद तेन मोक्षमवाप्नोति शुक्लगत्या न संशयः एकाग्रमष्टधा चित्तं तदैवैकात्मधारकं सम्प्रज्ञातसमाधिस्थं जानीहि साधु सत्तमा निरोधसङ्गितं चित्तं निर्वृत्तिरूपधारकम् असम्प्रज्ञातयोगस्थं जानीहि योगसेवया सिद्धिर्नाना विद्या प्रोक्ता भ्रान्तिदा तत्र सम्मता माया सा गणनाथस्य त्यक्तव्या योगसेवया पञ्चधा चित्तवृत्तिश्च बुद्धिरूपा प्रकीर्तिता सिद्ध्यर्थं सर्वलोकाश्च भ्रमयुक्ता भवन्त्यतः धर्मार्थकाममोक्षाणां सिद्धिभिन्ना प्रकीर्तिता ब्रह्मभूतकरी सिद्धि सत्यक्तव्या पञ्चधा सदा मोहदा सिद्धिरत्यन्त मोहधारकतां गता बुद्धि स चैव स सर्वत्र ताभ्यां खेलति विघ्नपः बुद्ध्या यद्बुध्यते तत्र पश्चान्मोहः प्रवर्तते अतो गणेशभक्त्या स मायया वर्जितो भवेत्
पञ्चधा चित्तवृत्तिश्च पञ्चधा सिद्धिमादरात् त्वक्वा गणेशयोगेन गणेशं भज भावतः ततः स गणराजस्य मन्त्रं तस्मै ददौ स्वयं गणानां त्वेति वेदोक्तं स विधिं मुनिसत्तमा तेन सम्पूजितो योगी प्रह्लादेन महात्मना ययोग्रीसमदो दक्षः स्वर्गलोकं विहाय सा प्रह्लादश्च तथा साधुः साधयित्वा विशेषतः युगं योगीन्द्रमुखं स शान्तिशद्धरकोऽभवत् विरोचनाय राज्यं स ददौ पुत्राय दैत्यपः गणेशभजने योगी सशक्तः सर्वदा भवत् सगुणं विष्णुरूपं च निर्गुणं ब्रह्मवाचकं गणेशेन धृतं सर्वं कलांसेन न संशयः एवं ज्ञात्वा महायोगी प्रह्लादो भेदमाश्रितः हृदि चिन्तामणिं ज्ञात्वा भजदनन्यभावनः स्वल्पकालेन दैत्येन्द्रः शान्तियोगपरायणः शान्तिं प्राप्तो गणेशैनैक भावो भवत्तत्परः शापश्चैव गणेशेन प्रह्लादस्य निराकृतः न पूर्णदुष्टसङ्गेन भ्रान्तो भून्मयि मानद एवं मदं परित्यज हैकदन्तसमाश्रयात् असुरोऽपि महायोगी प्रह्लादः स बभूवः एतत् प्रह्लादमाहात्म्यं यः शृणोति नरोत्तमः पठेद्वा तस्य सततं भवेदोप्सितदायकम्। श्रीगणेशाय नमः। अधुना शृणु देवस्य साधनं योगदं परं साधयित्वा स्वयं योगी भविष्यसि न संशयः। स्वानन्दः स्वविहारेण संयुक्तश्च विशेषतः सर्वसंयोगकारित्वात् गणेशो माययायुतः विहारेण विहीनश्च योगो निर्मायिकः स्मृतः संयोगाभेदहीनत्वाद् भवः गणनायकः संयोगायोगयोर्योगः पूर्णयोगसत्त्वयोगिनः प्रह्लादगणनाथस्तु पूर्णो ब्रह्ममयः परः योगिनं तं गणाधीशं प्राप्नुवन्तश्च दैत्यप बुद्धिः सा पञ्चधा जाता चित्तरूपा स्वभावतः तस्य माया द्विधा प्रोक्ता प्राप्नुवन्तीह योगिनः तं विधिं पूर्णभावेन संयोगायोगवर्जितः क्षिप्तं मूढं च विक्षिप्तमेकाग्रं च निरोधकं पञ्चधा चित्तवृत्तिश्च सा माया गणपस्य वै क्षिप्तं मूढं च चित्तं च यत्कर्मणि च विकर्मणि संस्थितं तेन विश्वं वै चलति स्वस्वभावतः अकर्मणि च विक्षिप्तं चित्तं जानीहि मानद तेन मोक्षमवाप्नोति शुक्लगत्या न संशयः एकाग्रमष्टधा चित्तं तदैवैकात्मधारकं सम्प्रज्ञातसमाधिस्थं जानीहि साधु सत्तमा निरोधसङ्गितं चित्तं निर्वृत्तिरूपधारकम् असम्प्रज्ञातयोगस्थं जानीहि योगसेवया सिद्धिर्नाना विद्या प्रोक्ता भ्रान्तिदा तत्र सम्मता माया सा गणनाथस्य त्यक्तव्या योगसेवया पञ्चधा चित्तवृत्तिश्च बुद्धिरूपा प्रकीर्तिता सिद्ध्यर्थं सर्वलोकाश्च
भ्रमयुक्ता भवन्त्यतः धर्मार्थकाममोक्षाणां सिद्धिभिन्ना प्रकीर्तिता ब्रह्मभूतकरी सिद्धि सत्यक्तव्या पञ्चधा सदा मोहदा सिद्धिरत्यन्त मोहधारकतां गता बुद्धि स चैव स सर्वत्र ताभ्यां खेलति विघ्नपः बुद्ध्या यद्बुध्यते तत्र पश्चान्मोहः प्रवर्तते अतो गणेशभक्त्या स मायया वर्जितो भवेत् पञ्चधा चित्तवृत्तिश्च पञ्चधा सिद्धिमादरात् त्वक्वा गणेशयोगेन गणेशं भज भावतः ततः स गणराजस्य मन्त्रं तस्मै ददौ स्वयं गणानां त्वेति वेदोक्तं स विधिं मुनिसत्तमा तेन सम्पूजितो योगी प्रह्लादेन महात्मना ययोग्रीसमदो दक्षः स्वर्गलोकं विहाय सा प्रह्लादश्च तथा साधुः साधयित्वा विशेषतः युगं योगीन्द्रमुखं स शान्तिशद्धरकोऽभवत् विरोचनाय राज्यं स ददौ पुत्राय दैत्यपः गणेशभजने योगी सशक्तः सर्वदा भवत् सगुणं विष्णुरूपं च निर्गुणं ब्रह्मवाचकं गणेशेन धृतं सर्वं कलांसेन न संशयः एवं ज्ञात्वा महायोगी प्रह्लादो भेदमाश्रितः हृदि चिन्तामणिं ज्ञात्वा भजदनन्यभावनः स्वल्पकालेन दैत्येन्द्रः शान्तियोगपरायणः शान्तिं प्राप्तो गणेशैनैक भावो भवत्तत्परः शापश्चैव गणेशेन प्रह्लादस्य निराकृतः न पूर्णदुष्टसङ्गेन भ्रान्तो भून्मयि मानद एवं मदं परित्यज हैकदन्तसमाश्रयात् असुरोऽपि महायोगी प्रह्लादः स बभूवः एतत् प्रह्लादमाहात्म्यं यः शृणोति नरोत्तमः पठेद्वा तस्य सततं भवेदोप्सितदायकम् श्रीगणेशाय नमः। अधुना शृणु देवस्य साधनं योगदं परं साधयित्वा स्वयं योगी भविष्यसि न संशयः स्वानन्दः स्वविहारेण संयुक्तश्च विशेषतः सर्वसंयोगकारित्वात् गणेशो माययायुतः विहारेण विहीनश्च योगो निर्मायिकः स्मृतः संयोगाभेदहीनत्वाद् भवः गणनायकः संयोगायोगयोर्योगः पूर्णयोगसत्त्वयोगिनः प्रह्लादगणनाथस्तु पूर्णो ब्रह्ममयः परः योगिनं तं गणाधीशं प्राप्नुवन्तश्च दैत्यप बुद्धिः सा पञ्चधा जाता चित्तरूपा स्वभावतः तस्य माया द्विधा प्रोक्ता प्राप्नुवन्ति ह योगिनः तं विद्धिं पूर्णभावेन संयोगायोगवर्जितः क्षिप्तं मूढं च विक्षिप्तमेकाग्रं च निरोधकं पञ्चधा चित्तवृत्तिश्च सा माया गणपस्य वै क्षिप्तं मूढं च चित्तं च यत्कर्मणि च विकर्मणि संस्थितं तेन विश्वं वै चलति स्वस्वभावतः अकर्मणि च विक्षिप्तं चित्तं जानीहि मानद तेन मोक्षमवाप्नोति शुक्लगत्या न संशयः एकाग्रमष्टधा चित्तं
तदैवैकात्मधारकं सम्प्रज्ञातसमाधिस्थं जानीहि साधु सत्तमा। निरोधसंगितं चित्तं निर्वृत्तिरूपधारकम् असम्प्रज्ञातयोगस्थं जानीहि योगसेवया। सिद्धिनानाविद्या प्रोक्ता भ्रान्तिदा तत्र सम्मता माया सा गणनाथस्य त्यक्तव्या योगसेवया। पञ्चधा चित्तवृत्तिश्च बुद्धिरूपा प्रकीर्तिता सिद्ध्यर्थं सर्वलोकाश्च भ्रमयुक्ता भवन्त्यतः। धर्मार्थकाममोक्षाणां सिद्धिभिन्ना प्रकीर्तिता ब्रह्मभूतकरी सिद्धि सत्यक्तव्या पञ्चधा सदा। मोहदा सिद्धिरत्यन्त मोहधारकतां गता बुद्धि स चैव स सर्वत्र ताभ्यां खेलति विघ्नपः। बुद्ध्या यद्बुध्यते तत्र पश्चान्मोहः प्रवर्तते अतो गणेशभक्त्या स मायया वर्जितो भवेत्। पञ्चधा चित्तवृत्तिश्च पञ्चधा सिद्धिमादरात् त्वक्वा गणेशयोगेन गणेशं भज भावतः। ततः स गणराजस्य मन्त्रं तस्मै ददौ स्वयं गणानां त्वेति वेदोक्तं स विधिं मुनिसत्तमा। तेन सम्पूजितो योगी प्रह्लादेन महात्मना ययोग्रीसमदो दक्षः स्वर्गलोकं विहाय सा। प्रह्लादश्च तथा साधुः साधयित्वा विशेषतः युगं योगीन्द्रमुखं स शान्तिशद्धरकोऽभवत्। विरोचनाय राज्यं स ददौ पुत्राय दैत्यपः। गणेशभजने योगी सशक्तः सर्वदाभवत्। सगुणं विष्णुरूपं च निर्गुणं ब्रह्मवाचकं गणेशेन धृतं सर्वं कलांसेन न संशयः। एवं ज्ञात्वा महायोगी प्रह्लादो भेदमाश्रितः हृदि चिन्तामणिं ज्ञात्वा भजदनन्यभावनः। स्वल्पकालेन दैत्येन्द्रः शान्तियोगपरायणः शान्तिं प्राप्तो गणेशैनैक भावो भवत्तत्परः। शापश्चैव गणेशेन प्रह्लादस्य निराकृतः न पूर्णदुष्टसङ्गेन भ्रान्तो भून्मयि मानद। एवं मदं परित्यज हैकदन्तसमाश्रयात् असुरोऽपि महायोगी प्रह्लादः स बभूवः। एतत् प्रह्लादमाहात्म्यं यः शृणोति नरोत्तमः पठेद्वा तस्य सततं भवेदोप्सितदायकम्। श्रीगणेशाय नमः। अधुना शृणु देवस्य साधनं योगदं परं साधयित्वा स्वयं योगी भविष्यसि न संशयः। स्वानन्दः स्वविहारेण संयुक्तश्च विशेषतः सर्वसंयोगकारित्वात् गणेशो माययायुतः। विहारेण विहीनश्च योगो निर्मायिकः स्मृतः संयोगाभेदहीनत्वाद् भवः गणनायकः। संयोगायोगयोर्योगः पूर्णयोगसत्त्वयोगिनः। प्रह्लादगणनाथस्तु पूर्णो ब्रह्ममयः परः। योगिनं तं गणाधीशं प्राप्नुवन्तश्च दैत्यप। बुद्धिः सा पञ्चधा जाता चित्तरूपा स्वभावतः। तस्य माया द्विधा प्रोक्ता प्राप्नुवन्ति ह योगिनः।
तं विद्धिं पूर्णभावेन संयोगायोगवर्जितः क्षिप्तं मूढं च विक्षिप्तमेकाग्रं च निरोधकं पञ्चधा चित्तवृत्तिश्च सा माया गणपस्य वै क्षिप्तं मूढं च चित्तं च यत्कर्मणि च विकर्मणि संस्थितं तेन विश्वं वै चलति स्वस्वभावतः अकर्मणि च विक्षिप्तं चित्तं जानीहि मानद तेन मोक्षमवाप्नोति शुक्लगत्या न संशयः एकाग्रमष्टधा चित्तं तदैवैकात्मधारकं सम्प्रज्ञातसमाधिस्थं जानीहि साधु सत्तमा निरोधसंगितं चित्तं निर्वृत्तिरूपधारकम् असम्प्रज्ञातयोगस्थं जानीहि योगसेवया सिद्धिनाना विद्या प्रोक्ता भ्रान्तिदा तत्र सम्मता माया सा गणनाथस्य त्यक्तव्या योगसेवया पञ्चधा चित्तवृत्तिश्च बुद्धिरूपा प्रकीर्तिता सिद्ध्यर्थं सर्वलोकाश्च भ्रमयुक्ता भवन्त्यतः धर्मार्थकाममोक्षाणां सिद्धिभिन्ना प्रकीर्तिता ब्रह्मभूतकरी सिद्धि सत्यक्तव्या पञ्चधा सदा मोहदा सिद्धिरत्यन्त मोहधारकतां गता बुद्धि स चैव स सर्वत्र ताभ्यां खेलति विघ्नपः बुद्ध्या यद्बुध्यते तत्र पश्चान्मोहः प्रवर्तते अतो गणेशभक्त्या स मायया वर्जितो भवेत् पञ्चधा चित्तवृत्तिश्च पञ्चधा सिद्धिमादरात् त्वक्त्वा गणेशयोगेन गणेशं भज भावतः ततः स गणराजस्य मन्त्रं तस्मै ददौ स्वयं गणानां त्वेति वेदोक्तं स विधिं मुनिसत्तमा तेन सम्पूजितो योगी प्रह्लादेन महात्मना ययोग्रीसमदो दक्षः स्वर्गलोकं विहाय सा प्रह्लादश्च तथा साधुः साधयित्वा विशेषतः युगं योगेन्द्रमुखं स शान्तिशद्धरकोऽभवत् विरोचनाय राज्यं स ददौ पुत्राय दैत्यपः गणेशभजने योगी सशक्तः सर्वदा भवत् सगुणं विष्णुरूपं च निर्गुणं ब्रह्मवाचकं गणेशेन धृतं सर्वं कलांसेन न संशयः एवं ज्ञात्वा महायोगी प्रह्लादो भेदमाश्रितः हृदि चिन्तामणिं ज्ञात्वा भजदनन्यभावनः स्वल्पकालेन दैत्येन्द्रः शान्तियोगपरायणः शान्तिं प्राप्तो गणेशैनैक भावो भवत्तत्परः शापश्चैव गणेशेन प्रह्लादस्य निराकृतः न पूर्णदुष्टसङ्गेन भ्रान्तो भून्मयि मानद एवं मदं परित्यज हैकदन्तसमाश्रयात् असुरोऽपि महायोगी प्रह्लादः स बभूवः एतत् प्रह्लादमाहात्म्यं यः शृणोति नरोत्तमः पठेद्वा तस्य सततं भवेदोप्सितदायकम् श्रीगणेशाय नमः। अधुना शृणु देवस्य साधनं योगदं परं साधयित्वा स्वयं योगी भविष्यसि न संशयः स्वानन्दः स्वविहारेण संयुक्तश्च विशेषतः सर्वसंयोगकारित्वात् गणेशो मायया युतः विहारेण विहीनश्च
योगो निर्मायिकः स्मृतः संयोगाभेदहीनत्वाद् भवहा गणनायकः संयोगायोगयोर्योगः पूर्णयोगसत्त्वयोगिनः प्रह्लादगणनाथस्तु पूर्णो ब्रह्ममयः परः योगिनं तं गणाधीशं प्राप्नुवन्तश्च दैत्यप बुद्धिः सा पञ्चधा जाता चित्तरूपा स्वभावतः तस्य माया द्विधा प्रोक्ता प्राप्नुवन्तीह योगिनः तं विद्धिं पूर्णभावेन संयोगायोगवर्जितः क्षिप्तं मूढं च विक्षिप्तमेकाग्रं च निरोधकं पञ्चधा चित्तवृत्तिश्च सा माया गणपस्य वै क्षिप्तं मूढं च चित्तं च यत्कर्मणि च विकर्मणि संस्थितं तेन विश्वं वै चलति स्वस्वभावतः अकर्मणि च विक्षिप्तं चित्तं जानीहि मानद तेन मोक्षमवाप्नोति शुक्लगत्या न संशयः एकाग्रमष्टधा चित्तं तदैवैकात्मधारकं सम्प्रज्ञातसमाधिस्थं जानीहि साधु सत्तमा निरोधसङ्गितं चित्तं निर्वृत्तिरूपधारकम् असम्प्रज्ञातयोगस्थं जानीहि योगसेवया सिद्धिनानाविद्या प्रोक्ता भ्रान्तिदा तत्र सम्मता माया सा गणनाथस्य त्यक्तव्या योगसेवया पञ्चधा चित्तवृत्तिश्च बुद्धिरूपा प्रकीर्तिता सिद्ध्यर्थं सर्वलोकाश्च भ्रमयुक्ता भवन्त्यतः धर्मार्थकाममोक्षाणां सिद्धिभिन्ना प्रकीर्तिता ब्रह्मभूतकरी सिद्धि सत्यक्तव्या पञ्चधा सदा मोहदा सिद्धिरत्यन्त मोहधारकतां गता बुद्धि स चैव स सर्वत्र ताभ्यां खेलति विघ्नपः बुद्ध्या यद्बुध्यते तत्र पश्चान्मोहः प्रवर्तते अतो गणेशभक्त्या स मायया वर्जितो भवेत् पञ्चधा चित्तवृत्तिश्च पञ्चधा सिद्धिमादरात् त्वक्वा गणेशयोगेन गणेशं भज भावतः ततः स गणराजस्य मन्त्रं तस्मै ददौ स्वयं गणानां त्वेति वेदोक्तं स विधिं मुनिसत्तमा तेन सम्पूजितो योगी प्रह्लादेन महात्मना ययोग्रीसमदो दक्षः स्वर्गलोकं विहाय सा प्रह्लादश्च तथा साधुः साधयित्वा विशेषतः युगं योगीन्द्रमुखं स शान्तिशद्धरकोऽभवत् विरोचनाय राज्यं स ददौ पुत्राय दैत्यपः गणेशभजने योगी सशक्तः सर्वदा भवत् सगुणं विष्णुरूपं च निर्गुणं ब्रह्मवाचकं गणेशेन धृतं सर्वं कलांसेन न संशयः एवं ज्ञात्वा महायोगी प्रह्लादो भेदमाश्रितः हृदि चिन्तामणिं ज्ञात्वा भजदनन्यभावनः स्वल्पकालेन दैत्येन्द्रः शान्तियोगपरायणः शान्तिं प्राप्तो गणेशैनैक भावो भवत्तत्परः शापश्चैव गणेशेन प्रह्लादस्य निराकृतः न पूर्णदुष्टसङ्गेन भ्रान्तो भून्मयि मानद एवं मदं परित्यज हैकदन्तसमाश्रयात् असुरोऽपि महायोगी
प्रह्लादः स बभूवः। एतत् प्रह्लादमाहात्म्यं यः शृणोति नरोत्तमः पठेद् वा तस्य सततं भवेदोप्सितदायकम् इति मुद्गलपुराणोक्तं श्रीप्रह्लादकृत गणेशस्तोत्रसम्पूर्णम्।